ంశాత్సవ వర్ణనం హయ విద్యాలత్సవం గతవ్యక్రమ కథ సమ్య ఆసీత్ పరంకి దీర్ఘ కార్యక్రమ ఆసీ కెకే కార్యక్రమా ఆసన్ नूतनानाम् कार्यक्रमाणाम् आयोजनम् कृतवन्तः राजस्थानीगीतस्य नृत्यम् बालिकानाम् आसीत् बालकानाम् हिन्दीगीतस्य नृत्यम् आसीत् नृत्यम नैव शिक्षकाणाम् संस्कृतनाटकम् आसीत् ते सम्यक् न कृतवन्तः जनाः अपि నాటకం నా ఆరంభే యువతీనా స్వాగత నృత్య అపర్రమ అతిష్ట పంచభూతానా ప్రథమం భూమి ఆకాశ పవన పవక जलम् एतेषाम् पृथक् नित्यम् अनन्तरम् सर्वेषाम् मिलित्वा नित्यम्, मध्ये मध्ये सम्भाषणम् इत्युक्ते नृत्यरूपकम् आसीत् कार्यक्रमस्तु सम्यगासीत् तथैव अलङ्कारा अपि आसन् किम् दीपानाम् अलङ्कारः ध्वनिवर्धकानाम् पुष्पाणाम् फलानाम् इत्यादीनां बहुविधाः अलङ्काराः आसन्